प्राञ्जलिः प्राह विप्रर्षिर्नाम सङ्ग्रहमादिदः उपमन्युरुवाच ब्रह्म प्रोक्तैर् ऋषि प्रोक्तैर्वेद वेदाङ्गसम्भवैः सर्वलोकेषु विख्यातम् स्तुत्यं स्तोष्यामि नामभिः महद्भिर्भिः तैः सत्यै सिद्धैः सर्वार्थसाधकैः ऋषिणा तण्डिना भक्त्या कृतैर्वेदकृतात्मना यथोक्तैः साधु भिख्यातैर्मुनिभिस्तत्त्वदर्शिभिः प्रवरम् प्रथमम् स्वर्ग्यम् सर्वभूतहितम् शुभम् श्रुतैः सर्वत्र जगति लोका ब्रह्म लोकावतारितैः सत्यैस्तत्परमम् ब्रह्म ब्रह्म प्रोक्तम् सनातनम् वक्ष्ये यदुकुलश्रेष्ठ कुलश्रेष्ठ मम वरयैनम् भवन् देवम् भक्तस्त्वम् परमेश्वरम् तेन ते श्रावयिष्यामि यत्तद् ब्रह्म सनातनम् न शक्यम् विस्तरात् कृत्स्नम् वक्तुम् सर्वस्य केनचित् युक्तैनापि विभूतीनामपि वर्षशतैरपि यस्यादिर्मध्यमन्तम् च सुरैरपि न गम्यते कस्तस्य शक्नुयाद् वक्तुम् गुणान् किन्तु देवस्य महतः सङ्क्षिप्तार्थ शक्तितश्चरितम् वक्ष्ये प्रसादात् धीमतः अप्राप्यतु ततोऽनुज्ञाम् न शक्यस्तोतुमीश्वरः यदा तेनाभ्यनुज्ञातः स्तुतो वैसतदामया तदा मया अनादिनि धनस्याहम् जगद्योनिर्महात्मनः नाम्नाम् कञ्चित् समुद्देशम् वरदस्य वरेण्यस्य विश्वरूपस्य धीमतः शृणुनाम्नाञ्च यङ्कृष्ण यदुक्तम् पद्मयोनिना दश नाम सहस्राणि यान्याः प्रपितामहः तानि निर्मध्य मनसा दग्नो घृतमिवोद्धृतम् गिरेः सारम् यथा हेम पुष्पसारम् यथा मधु घृतात्सारम् यथा मण्डस्तथैतत्सारमुद्धृतम् सर्वपापापहमिदम् चतुर्वेद समन्वितम् प्रयत्नेनाधिगन्तव्यम् धार्यञ्च प्रयतात्मना माङ्गल्यम् पौष्टिकम् चैव रक्षोघ्नम् पावनम् महत् इदं भक्ताय दातव्यं श्रद्दधानास्तिकाय च नाश्रद्दधानरूपाय नास्तिकायाचितात्मने यश्चाभ्यसूयते देवं कारणात्मानमीश्वरम् स याति सः पूर्वैः सहात्मजैः ध्यानमिदम् योगमिदम् ध्येयमनुत्तमम् इदम् जप्यमिदम् ज्ञानम् रहस्यमिदमुत्तमम् यम् ध्यात्वा अन्तकालेऽपि गच्छेत परमाङ्गतिम् पवित्रम् मङ्गलम् मेध्यम् कल्याणमिदमुत्तमम् इदम् ब्रह्मा पुरा कृत्वा सर्वलोक सर्वस्तवानाम् राजत्वे दिव्यानाम् समकल्पयत् तदा प्रभृति चैवायमीश्वरस्य महात्मनः स्तव राज इति ख्यातो जगत्यमरपूजितः ब्रह्मलोकादयम् स्वर्गे स्तव राजोऽवतारितः यतस्तण्डिः पुरा प्राप तेन तण्डि स्वर्गाच्चैवात्र भूर्लोकम् सर्वमङ्गलमाङ्गल्यं मङ्गलमाङ्गल्यम् सर्वपाप प्रणाशनम् निगदिष्ये महाबाहो स्तवानामुत्तमम् स्तवम् ब्रह्मणामपि यद् पराणामपि यत् तेजसामपि यत् यत्तपः शान्तानामपि यः शान्तो द्युतीनामपि या द्युतिः दान्तानामपि यो दान्तो धीमतामपि याचधीः देवानामपि यो देवऋषीणामपि यस्तृषिः यज्ञानामपि यो यज्ञः शिवानामपि यः शिवः रुद्राणामपि यो रुद्रप्रभा प्रभवतामपि योगिनामपि यो प्रभवता योगी यो, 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 कारणानाम् च कारणम् यतो लोकाः सम्भवन्ति न भवन्ति यतः पुनः सर्वभूतात्मभूतस्य हरस्यामित तेजसः अष्टोत्तरसहस्रम् तु नाम्नाम् सर्वस्य मे शृणु यच्छ्रुत्वा मनुजव्याघ्र सर्वान् कामान् अवाप्स्यसि स्तोत्रम् स्थिरस्थानुः प्रभुर्भीमः प्रवरो वरः सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः जटी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः हरश्च हरिनाश्च सर्वभूतहर प्रभुः प्रवृत्तिश्च निवृत्तिश्च नियतशाश्वतो ध्रुवः श्मशानवासि भगवान् खच रोगोचरोर्दनः अभिवाद्यो महाकर्मा तपस्वीभूतभावनः उन्मत्तवेष प्रच्छन्नः सर्वलोकप्रजापतिः महारूपो महाकायो वृषरूपो महायशाः महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः लोकपालोन्तर्हितात्मा प्रसादो हयगर्दभिः पवित्रं च महांश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयम्भूत आदिरादिकरो निधिः सहस्राक्षो विशालाक्षः सोमो नक्षत्रसाधकः चन्द्रः ग्रहपतिर्वरः ग्रह अत्रिरत्र्या नमस्कर्ता मृगबाणार्पणो नघः महातपा घोरतपा साधकः संवत्सर करो मन्त्रः प्रमाणम् तपः योगी योज्यो महाबीजो महारेता महाबलः सुवर्णरेता सर्वज्ञः सुबीजो बीजवाहनः दश बाहुस्त्वनिमिषो नीलकण्ठ उमापतिः विश्वरूपः स्वयं श्रेष्ठो बलवीरो बलो गणः गणकर्ता गणपतिर्दिग्वासा काम एव च मन्त्रवित् परमो मन्त्रः सर्वभावकरो हरः कमण्डलुधरोधन्वी बाणहस्तः कपालवान् अशनीशत खड्गी महान् सुरूपश्च तेजस्तेजस्करो निधिः उष्णीषी च सुवक्त्रश्च उद ग्रोविन दीर्घश्च हरिकेशश्च सुतीर्थकृष्ण एव च शृगालरूपः सिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गन्धधारी कपर्द्यपि ऊर्ध्वरेता ऊर्ध्वलिङ्गर्ध्वशायी नभः स्थलः त्रिजटी चीरवासाश्च सेनापतिर्विभुः अहश्चरो नक्तञ्चरस्तिग्मन्युः सुवर्चसः गजहादैत्यहाकालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च आर्द्रचर्माम्बरावृतः कालयोगी महानादः सर्वकामश्च निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुरमितो गतिः नृत्यप्रियो नृत्यनर्तो नर्तकः सर्वलालसः घोरो महातपापाशो पाशो नित्यो गिरिरुहो नभः सहस्रहस्तो विजयो व्यवसायो यतन्द्रितः अधर्षणो धर्षणात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुसहो मध्यमस्तथा तेजोपहारी बलः मुदितोऽर्थोचितो वरः गम्भीरघोषो गम्भीरो गम्भीर न्यग्रोधरूपो न्यग्रोधो वृक्षकर्णस्थितिर्विभुः सुतीक्ष्णदशनश्चैव महाकायो महाननः विश्वक्सेनो हरिर्यज्ञः संयुगापीडवाहनः तीक्ष्णतापश्च हर्यश्वः सहायः कर्म विष्णुप्रसादितो यज्ञः समुद्रो वडवामुखः हुताशनसहायश्च प्रशान्तात्मा हुताशनः हु। उग्र तेजा महातेजा जन्यो विजयकालवित् ज्योतिषामयनम् सिद्धिः सर्वविग्रह एव च शिखि मुण्डी जटी ज्वाली मूर्तिजो मूर्धगोबली वीपन वीताली खली कालकटङ्कटः नक्षत्रविग्रहमतिर्गुणबुद्धिर्लयो गमः प्रजापतिर्विश्वबाहुर्विभागः सर्वगोमुखः विमोचनस्तु सरणो हिरण्यकवचोद्भवः मेढ्रजो बलचारी च चा महीचारी श्रुतस्तथा सर्वतूर्य निनादी च व्यालरूपो गुहावासी गुहो माली तरङ्गवित् त्रिदशस्त्रिकाल दृक्कर्म सर्वबन्ध विमोचनः बंधनस्त्व सुरेंद्राणाम युधि शत्रुविनाशनः साङ्ख्यप्रसादो दुर्वासः सर्वसाधुनिषेवितः प्रस्कन्दनो विभागज्ञो तुल्यो यज्ञविभागवित् सर्ववासः सर्वचारी दुर्वासावासवो हैमो हेमकरो सर्वधारी धरोत्तमः लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः सङ्ग्रहो निग्रहः कर्ता सर्पचीरनिवासनः मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः सर्वकालप्रसादश्च सुबलोबलरूपदृक् सर्वकामवरश्चैव सर्वदः सर्वतोमुखः आकाशनिर्विरूपश्च निपाति ह्यवशः खगः रौद्ररूपोऽंशुरादित्यो बहुरश्मिः सुवर्चसी वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशकरोकरः मुनिरात्मनिरालोकः सम्भग्नश्च सहस्रदः पक्षी च पक्षरूपश्च अतिदीप्तो विषम्पतिः उन्मादो मदनः कामो यश्वत्थोर्थकरो यशः वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थः सिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपणो मृतुरव्ययः महासेनो विशाखश्च षष्टि गवां पतिः वज्रहस्तश्च विष्कम्भी चमूस्तम्भनये वचः वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः वाचस्पत्यो वाचसनो नित्यमाश्रम पूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशान ईश्वरः कालो निशाचारी पिनाकवान् निमित्तस्थो निमित्तञ्च नन्दिर्नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहन्ता च कालो ब्रह्मा पितामहः चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च सुराध्यक्षो योगाध्यक्षो युगावहः बीजाध्यक्षो बीजकर्ता अध्यात्मानुगतो बलः इतिहासः सकल्पश्च गौतमोऽथ निशाकरः दम्भो यदम्भो वैदम्भो वश्यो वशकरः कलिः लोककर्ता पशुपतिर्महाकर्ता ह्यनौषधः अक्षरम् परमम् ब्रह्म बलवच्छक्र एव च नीतिर्यनीतिः शुद्धात्मा शुद्धो मान्यो गतागतः बहु प्रसादः सुस्वप्नो दर्पणोऽथ त्वमित्रजित् वेदकारो मन्त्रकारो विद्वान् समरमर्दनः महामेघनिवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो अतिधूम्रो हुतो हविः वृषणः शङ्करो नित्यम् वर्चस्वी धूमकेतनः नीलस्तथाङ्गलुब्धश्च शोभनो निरवग्रहः स्वस्तिदः स्वस्ति भावश्च भागी भागकरो लघुः उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियम् सर्वदेहिनाम् महापादो महाहस्तो महाकायो महायशाः महामूर्धा महामात्रो महानेत्रो निशालयः महान्तको महाकर्णो महोष्टश्च महाहनुः महानासो महाकम्बुर्महाग्रीव श्मशानभाक् महावक्षा महोरस्को यन्तरात्मा मृगालयः लम्बनो लम्बितोष्टश्च महामायप्पयोनिधिः महादन्तो महादंष्ट्रो महाजिह्वो महामुखः महानखो महारो महाकोशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययोगिरिसाधनः स्नेहनो स्नेहनश्चैव अचितश्च महामुनिः वृक्षाकारो वृक्षकेतुरनलो वायुवाहनः गण्डली मेरुधामा च देवाधिपतिरेव च अथर्वशीष सामास्य ऋक्सहस्राविते क्षणः यजुपादभुजो गुह्यः प्रकाशो जङ्गमस्तथा प्रसादश्च अभिगम्य सुदर्शनः उपकारः प्रियः सर्वः कनकः काञ्चनच्छविः नाभिर्नन्दिकरो पुष्करस्थपति स्थिरः द्वादशस्त्रासनश्चाद्यो यज्ञो नक्तङ्कलिश्च कालश्च मकरः कालपूजितः सगणोऽगणकारश्च भूतवाहनसारथिः भस्मशयो भस्मगोप्ता गोप्ता भस्म लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थ विशालशाखस्ताम्रोष्ठोऽयम्बुजालः सुनिश्चलः कपिलः कपिशः शुक्ल आयुश्चैव परोपरः गन्धर्वो यदि तिस्ताक्ष्यः सुविज्ञेय सुशारदः परश्वधायुधो देवो अनुकारी सुबान्धवः तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादोऽ निन्दितः सर्वाङ्गरूपो मायावीसुहृदोऽलो नलः बन्धनो बन्धकर्ता च सुबन्धन विमोचनः स महायुधः बहुधा निन्दितः शर्वः शङ्करः शङ्करो धनः अमरेशो महादेवो विश्वदेवः सुरारिः अहिर्बुध्न्यो निलाभश्च चेकितानो हविस्तथा अजैकपाच्य कापाली त्रिशङ्कुरजितः शिवः धन्वन्तरिर्धोमकेतु स्कन्दो वैश्रवणस्तथा धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः प्रभावः सर्व गोवायुरर्यमा सविता रविः पुशङ्घुश्च विधाता च मान्धाता भूतभावनः विभुर्वर्णविभावी च सर्वकामगुणावहः पद्मनाभो महागर्भश्चन्द्रवक्त्रो निलो नलः बलवंश्चोपशान्तश्च पुराणपुण्यचञ्चुरी कुरु कर्ता गुणौषधः सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः देवदेवः सुखासक्तः सदसत् सर्वरत्नवित् कैलासगिरिवासी च हिमवद्गिरिसंशयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो बकुलश्चन्दनश्चदः सारग्रीवो महाजत्रुरलोल्लश्च महौषधः सिद्धार्थकारी सिद्धार्थश्चन्दो व्याकरणोत्तरः सिंहनादः सिंहदंष्टः सिंहगः सिंहवाहनः प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः सारङ्गो नवचक्राङ्गः चक्राङ्गः केतुमाली सभावनः भूतालयो भूतपतिरहोरात्रमनिन्दितः वाहिता सर्वभूतानाम् निलयश्च विभुर्भवः अमोघः संयतो ह्यश्वो भोजनः प्राणधारणः धृतिमान् मतिमान् दक्षः सत्कृतश्च युगाधिपः गोपालिर्गोपतिर्ग्रामो गोचर्म वसनो हरिः हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनाम् प्रकृष्टारिर्महाहर्षो जित कामोजितेन्द्रियः गान्धारश्च सुवासश्च तपःसक्तो रतिर्नरः महागीतो महानृत्यो यपसरोगण महाकेतुर्महाधातुर्नैकसानुचरश्चलः आवेदनीय आदेशः सर्वगन्धसुखावहः तोरणस्तारणो वातः परिधिक्पतिखेचरः संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः नित्य आत्मसहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः आषाढश्च सुषाढश्च ध्रुवोथ हरिणोहरः वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापथः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रथयोगी च सर्वयोगी महाबलः समाम्नायो समानायस्तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रशुभाक्षो बहु कर्कषः रत्नप्रभूतो रत्नाङ्गो महार्णवनिपानवित् मूलं विशालो यमृतो व्यक्ता व्यक्तस्तपो निधिः आरोहणोऽधिरोहश्च शीलधारी महायशाः सेनाकल्पो महाकल्पो योगो युगकरो हरिः युगरूपो महारूपो महानागहनो न्यायनिर्वपणः पादपण्डितो यच लोपमः बहुमालो महामालः शशिहर विस्तारो लवणः कूपस्त्रियुगः सफलोदयः त्रिलोचनो विषण्णाङ्गो मणिविद्धो विद्धो जटाधरः विन्दुर्विसर्गस् सुमुखः शरः सर्वायुधः सहः निवेदनः सुखा जातः सुगन्धारो महाधनुः गन्धपाली च भगवान्नुत्थानः सर्वकर्मणाम् मन्थानो बहुलो वायुः सकलः सर्वलोचनः तलस्तालः करस्थाली ऊर्ध्वसंहननो महान् छत्रम् सुच्छत्रो विख्यातो लोकः सर्वाशयः क्रमः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः हर्यक्षः कुकुभो वज्री शतजिह्वः सहस्रपात् सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रम् त्रिककुण्मन्त्रः कनिष्ठ कृष्णपिङ्गलः ब्रह्मदण्डविनिर्माता शतघ्निपाश शक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्थिर्ब्रह्म कृद्ब्रह्मी ब्रह्मविद्ब्राह्मणो गतिः अनन्तरूपो नैकात्मा तिग्मतेजः स्वयम्भुवः ऊर्ध्वगात्मा पशुपतिर्वातरम् मनोजवः चन्दनी पद्मनालाग्रस्सुरभ्युत्तो नरः कर्णिकार महासृग् नीलमौलिः पिनाकधृत् उमापतिरुमाकान्तो जाह्नवी ऋदु वरो वराहो वरदो वरेण्यः सु महाप्रसादो महा दमनः शत्रुः श्वेतपिङ्गलः पीतात्मा परमात्मा च प्रयतात्मा प्रधान सर्वपार्श्वमुखस्यक्षो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः साध्यर्शिर्वसुरादित्यो विवस्वान् सवितामृतः व्यासः सर्गस् सुसङ्क्षेपो विस्तरः पर्ययो नरः ऋतुः संवत्सरो मासः पक्षः सङ्ख्यासमापनः कलः काष्ठा लवा मात्रा मुहूर्ताः क्षपाक्षणाः विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यस्तु निर्गमः सदसद्व्यक्तमव्यक्तम् पिता माता पितामहः स्वर्गद्वारम् मोक्षद्वारं मोक्षद्वारम् त्रिविष्टपम् निर्वाणं लादनश्चैव ब्रह्मलोकः परा गतिः देवासुरभि निर्माता देवासुर देवा देवा नमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवातिदेवो देवर्षिर्देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः सर्वदेवमयोचिन्त्यो देवतात्मात्मसम्भवः उद्भित्रिविक्रमो वैद्यो विरजो नीरजोमरः ईड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधो ग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तः शोभनो वज्री प्रासानाम् प्रभवो व्ययः गुहः कान्तो निजः सर्गः पवित्रम् सर्वपावनः शृङ्गि शृङ्गप्रियो शुरुंग बभ्रू राजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणाम् पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थः सिद्धभूतार्थो चिन्त्यः सत्यव्रतः शुचिः व्रताधिपः व्रता परब्रह्म भक्तानाम् परमागतिः विमुक्तो मुक्त श्रीमान् श्रीवर्धनो जगत् यथा प्रधानम् भगवानिति भक्त्या स्तुतो मया यन्न ब्रह्मादयो देवाविदुस्तत्त्वेन नर्षयः स्तोतव्यमर्च्यम् वन्द्यम् च कस्तोष्यति जगत्पतिम् भक्त्या त्वेवम् पुरस्कृत्य मया यज्ञपतिर्विभुः ततोऽभ्यनुद्याम् सम्प्राप्य स्तुतो मतिमताम् वरः शिवमेभिस्तुवन्देवन्नामभिः पुष्टिवर्धनैः नित्ययुक्तशुचिर्भक्तः प्राप्नोत्यात्मानमात्मना एतद्धि परमम् ब्रह्म परम् ब्रह्माधिगच्छति ऋषयश्चैव देवाश्च स्तुवन्त्येतेन तत्परम् स्तूयमानो महादेव स्तुष्यते नियतात्मभिः भक्तानुकम्पी भगवान् आत्मसंस्थाकरो विभुः तथैव च मनुष्येषु ये मनुष्यः प्रधानतः आस्तिका श्रद्दधानाश्च बहुभिर्जन्मभिस्तवैः भक्त्या अनन्यमीशानम् परम् देवम् सनातनम् कर्मणा मनसा वाचा भावेनामित तेजसः शयानाजाग्रमाणाश्च व्रजन्नुपविशंस्तथा उन्मिषन्निमिषंश्चैव चिन्तयन्तः पुनः पुनः शृण्वन्तः श्रावयन्तश्च कथयन्तश्च ते भवम् स्तुवन्त तुष्यन्ति च रमन्ति च जन्मकोटिसहस्रेषु नाना संसारयोनिषु जन्तोर्विगतपापस्य भवे भक्तिः प्रजायते उत्पन्ना च भवे भक्तिरनन्या सर्वभावतः भाविनः कारणे चास्य सर्वयुक्तस्य सर्वथा एतद्देवेषु दुष्प्रापम् मनुष्येषु न लभ्यते निर्विघ्नानिश्च लारुद्रे भक्तिद्रव्यभिचारिणि तस्यैव च प्रसादेन भक्तिरुत्पद्यते नृनाम् येन यान्ति तद्भावगतचेतसः ये सर्वभावानुगताः प्रपद्यन्ते महेश्वरम् प्रपन्नवत्सलो देवः संसारात्तान् समुद्धरेत् एवमन्ये विकुर्वन्ति देवाः संसारमोचनम् मनुष्याणामृते देवन्नान्या शक्तिस्तपो इति तेनेन्द्रकल्पेन भगवान् सदसत्पतिः कृत्तिवासास्तुतः कृष्णतण्डिना शुभबुद्धिना स्तवमेतम् भगवतो ब्रह्मा स्वयमधारयत् गीयते च स बुद्ध्येत ब्रह्मा शङ्करसन्निधौ इदम् पुण्यम् पवित्रम् च सर्वदा पापनाशनम् योगदम् मोक्षदम् चैव सर्गदन्तोषदम् तथा एवमेतत् पठन्ते य एकभक्त्या तु शङ्करम् या गतिः साङ्ख्य व्रजन्त्येतान् गतिम् तदा स्तवमेतम् प्रयत्नेन सदा रुद्रस्य सन्निधौ अब्दमेकम् चरेद्भक्तः प्राप्नुया फलम् एतद् रहस्यम् परमम् ब्रह्मणो हृदि संस्थितम् ब्रह्मा प्रोवाच शक्राय शक्र प्रोवाच मृत्यवे मृत्युप्रोवाच रुद्रेभ्यो रुद्रेभ्यस्तण्डिमागमत् महता तपसा प्राप्तस्तण्डिना ब्रह्म सद्मनि तण्डिः प्रोवाच शुक्राय गौतमाय च भार्गवः वैवस्वताय मनवे गौतमः प्राह माधव नारायणाय साध्याय समाधिष्ठाय धीमते यमाय प्राह भगवान् साध्यो नारायणोच्युतः नाचिकेताय भगवानाह वैव यमः मार्कण्डेयाय वार्ष्णेय नाचिकेतोऽभ्य भाषत मार्कण्डेयान्मया प्राप्तो नियमेन जनार्दन तवाप्यहम मित्रघ्नस्तवन् दद्याम् ह्यविश्रुतम् स्वर्ग्यमारोग्यमायुष्यन् धन्यम् वेदेन संमितम् नास्य विघ्नं विकुर्वन्ति दानवा यक्षराक्षसाः पिशाचा यातु धाना वा गुह्यका भुजगा अपि यः पठेत शुचि पार्थ ब्रह्मचारी जितेन्द्रियः अभग्नयोगो वर्षन्तु सोश्वमेधफलम् लभेत् इति श्रीमहाभारते अनुशासन पर्वणि श्री शिवसहस्र स्तोत्रम् सम्पूर्णम्